अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष वत्सा वनमोत्सवेन प्रावर्धतागो गणपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेऽवतीर्णः तदेव देवा अरबतास्तदा यत् कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीरामनाम्ना स्वसखस्य वाचा मोदादगास्तेनुककाननं त्वम् उत्तालताली निवहे त्वदुक्त्या बलेन दूतेत बलेन दोर्भ्यां मृदुकरश्चाभ्यपतत् पुरस्तात् फलोत्करोदेनुकदानवोऽपि समुद्यतो दैनुकपालनेऽहं कथं वदं दैनुकमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौघयोद्धारमधीगणस्त्वं तदीयभृत्यानपि जम्बुकत्वेनोपागताना ग्रजसंयुतस्त्वं जम्बूफलानीव तदा निरासात् कालेषु केलन् भगवन् निरास्तः विनिघ्नति त्वय्यत जम्बुकौघं सनामकत्वाद्वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धं व्यदितेति मन्ये तमावतारस्य फलं मुरारे सञ्जातमद्येति सुरैर्नुतस्त्वं सत्यं फलं जातमिहेतिहासी बालैः समं तालफलान्यभुङ्क्त्यः मधुद्रवसृन्ति बृहन्ति तानि फलानि मेदो भरभृन्ति भुक्त्वा तृप्तैश्च तृप्तैर्भवनं फलौघं वहद्विरागा खलु बालकैस्त्वं हतो हतो धेनुकयित्युपेत्य फलान्यदद्भिर्मधुराणि लोकैः जयेति जयेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात्।